येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन् ऋलृक् ए ओङ् ऐ औच् हयवरट् लण् यमगणनं जभै घडदश जबगडदश कप चट त चटतो कपैष सरहल इति माहेश्वराणि सूत्राणि। अष्टाध्यायी सूत्रपाठः चतुर्थोऽध्यायः तृतीयः पादः। युष्मदस्मदोरन्यतरस्याङ्खै च तस्मिन्नणि च युष्माकास्माकौ तव कममकावे कवचने अर्धाद्यत् परावराधमोत्तमपूर्वाच्च दिक्पूर्वपदार्थै च ग्रामजनपदैकदेशादैठयों मध्याह्नः असाम्प्रतिके द्विपादनुसमुद्रयै कालाठै श्राद्धे शरदः विभाषारोगातपयोः निशाप्रदोषाभ्यां च श्वसस्तुट् च सन्धिवेलादृतुनक्षत्रेभ्योऽन् प्रावृषएण्यः वर्षाभ्यष्टक् छन्दसि ठञ् वसन्ताच्च हेमन्ताच्च सर्वत्राञ्च तलोपश्च सायञ्चिरं प्राह्णे प्रगेव्ययेष् अव्ययेभ्यष्ट्युट्युलौ तुच्च उत्तमम्। विभाषा पूर्वाह्नः पराह्नाभ्याम् तत्र जातः प्रावृषार्थै प्रावृषार्थप्
प्रावृषष्ठप प्रावृषष्ठप संज्ञायां शरदो वै संज्ञायां शरदो वै संज्ञायां शरदो वै पूर्वाह्ना पराह्नार्द्रामूलप्रदोषावस्कराद्वन् पूर्वाह्ना पराह्नार्द्रामूलप्रदोषावस्कराद्वन् पूर्वाह्ना पराह्नार्द्रामूलप्रदोषावस्कराद्वन् पथः पन्थ च पथः पन्थ च अमावास्याया वा अमावास्याया वा अच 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 सिन्धपकराभ्याङ्कन् सिन्ध्वपकराभ्याङ्कन् अणयौ च अणयौ च एकनिमिषम् स्रविष्ठा फल्गुन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् श्रविष्ठा फल्गुन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् श्रविष्ठा फल्गुन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् स्थानान्तगोशालखरशालाच्च स्थानान्तगोशालखरशालाच्च वत्सशालाभिजितश्वयुगशतभिषजो वा वत्सशालाभिजितश्वयुक्षतभिषजो वा वत्सशालाभिजितश्वयुक्षतभिषजो वा नक्षत्रेभ्यो बहुलम् नक्षत्रेभ्यो बहुलम् कृतलब्धक्रीतकुशलाः कृतलब्धक्रीतकुशलाः प्रायभवः उपजानूपकर्णोपनिवेष्टक् सम्भूते इदानीम् एकेपि वक्तुमिच्छन्ति कृपया चाट् मध्ये मां सूचयन्तु अहम् आह्वयामि श्याम महोदय कृपया वदतु श्याम मीना 21 to 40 31 ओके पुच्छ भाण्ड चीवरानिं मुण्ड मिश्लश्लक्ष्ण लवण व्रत वस्त्र हल कल कृत तूस्तेभ्यो निच धातोरेकाचो हलादिः क्रिय समभिहारेयं नित्यं कौटिल्ये गतौ लुपसद चर झप झभ दह दश गृभ्यो भावगर्भायां सत्यापपाश रूप वीणा तूल श्लोक सेना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो निच हेतुमति च कण्वादिभ्यो यक गुपु धूप विच्छि पनि पनिभ्य आयः ऋतेरियं कमेर्निं आयादय आर्धधातु आद्यन्त धातवः स्यतासीर्लुटोः सिब्बहुलं लेखि कास् प्रत्यया दाम मन्त्रे लिटि इजादेश्च गुरुमतो नृच्छः दयायासश्च उषविद जागृत्योऽन्यस्य बीह्री भ्रुवां श्लुवच्च कृञ्चानुप्रयुज्यते लिटि विदां कुर्वन्तीत्यन्यतरस्याम् धन्यवादः महोदय धन्यवादः शंकर नारायण नमस्ते गुरुजी तृतीयाध्यायस्य चतुर्थः पादः 1 to 41 धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोट् लोटाहित्यौ वाचकध्वनाः समुच्चयेऽन्यतरस्याम् यथा विध्यनप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवदनस्य
छन्दसिनं व्यङ्लितः किमर्थे लेट उपसंवादसङ्गयोश्च किमर्थे तेन सेकतेन अध्येन तद्धे कद्धेन शद्धे शद्धेन तवै तवेन तवेन प्रयैरोहिष्यै अव्यतिष्यै विषयविच्छेद सुखनमलकमलौ ईश्वरेतो सङ्कसनौ कृत्यार्थे तवै केन यत्मना अवतक्षेत भावरक्षणे स्थेन कृणि वदेतरेहोतामे जन यत्तासन त्रिपुत्रदासन अलङ्घैरो प्रतिषेधयो प्राप्तांस्वा उदितामागयतिहार परावकयो गत समाकर्तकयो पूर्वकाले आधैक्ष्ण्यं च नयज्ञनाकांक्ष विभासाग्र प्रथमपूर्वेषु कर्मण्याक्रोशेते खमुयि स्वादिभुः अन्यदेवं कथमित्थं च तथा प्रयोगश्चेत् यथा तथा रसोया प्रतिवदने कर्मणि विविधास्वाकल्य यावतिमिन्दजीवो कर्मोदरयो पूरेः वर्षप्रमाणो लोपश्चास्यान्यतरस्यां सेलेक्नोपे निमूलयो शुष्कतोर्नरोक्षेषु समूलाक्पदीपेषुहन् क्रीं ग्रहः करणे हणः स्नेहणे पिषः हस्ते भर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः। धन्यवादाः। श्रीललिता Ram Mahodaya. Can I chant? Please. I want to chant Dvityadhyaya Prathama Pada 30 from 30. Tritiya Tatrutena Gunavachanena. Sir, Mahodaya? द्वितीयाध्याय वा? Mahodaya. सरी, ओके। तृतीया तत्कृतेन गुणवचनेन पूर्वसदृशसमोनार्थकलह निपुणमिश्रश्लक्ष्णैः कर्तृकरणे बहुलं कृत्तिरधिकार्थवचने अनेन व्यञ्जनं भक्ष्येण अन्नेन व्यञ्जनम् अस्तु महोदय। अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थपलिहित सुखरक्षितैः पञ्चमी भयेन अपेतापोडमुक्तपतितापत्रस्थैरल्पशः स्तोगान्तिकदूरार्थकृताचार्येण सप्तमी शौण्डैः सिद्धसुखबन्धैश्च वाण्येकक्षेपे कृत्यैर्नें न्यायां तेनाहोरात्रवर्यावाः तेनाहोरात्रवयवाः तत्र क्षेपे पात्रे समितात् यच्च पात्रे दयश्च नास्ति, दयश्च पूर्वकालै सर्वचर पूर्वकालैक श्रूयते वा महोदय? श्रूयते, वदतु। पूर्वकालैक सर्वचर पुण्यार्थवचने पूर्वकालैक सर्वजरत् पुराण नवकेवला समानाधिकरणेन अस्तु महोदय। पूर्वकालैक सर्वजर पुण्य नवकालैलाः समानाधिकरणेन किञ्चित् प्राब्लम् अस्ति महोदय अत्र। अस्तु, श्वः वदतु। रूपसुधा भगिनी। नमस्ते महोदय।
श्रूयते वा? श्रूयते। तृतीयाध्यायस्य तृतीय 40 वरके फस्ट प्रत्यय प्रत्यय परश्च आद्युदातश्च अनुदातौ सुपितौ गुप्तिच्किद्यः सन् मान् बदधान् शान्भ्यो दीर्घश्चाभ्यासस्य धातो कर्मण समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच् काम्यच्च उपमानादाचारे तत्थुह्यं सलोपश्च वृषादिभ्यो भूभ्यश्वे लोपश्च हलः लोहितादिजाग्यह्य कष्टाय क्रमणे कर्मणो रोमन्थ तपोभ्यां वर्तिचरोः बाष्पोष्णाभ्यामुद्वमने शब्दवैरकलह बृहन्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङः क्यच् उच्च भाण्डचीवराण्यङ् मुण्डमिश्रश्लक्ष्णलवण व्रतवस्त्रहलकलस्तुस्तेभ्यो निच धातोरेकाचो हलादे सपविहारे यङ् नित्यं कौटिल्ये गतौ लुपसदचर जप दह दह लुपसदचर जप जप दह दशगृभ्यो भावगर्भायां सत्यापपाशरूप वीणातूल श्लोक सेनालो मत्वच वर्म वर्ण चूर्ण चुरादिभ्यो निच हेतुमति च खण्ड्वादिभ्यो यत् ऋतेरि यङ् अमेर्निङ् आयादयाद धातुके वा सनाद्यन्ता धातवः स्यतासि लुतोः सिब्बहुलं लेटि कास् प्रत्ययादाम मन्त्रे लिटि इषविद इजादेश्च गुरुमतो नृत्यः इजादेश्च गुरुमतो नृत्यः दयायासश्च उषविद जागृभ्योऽन्यतरस्यां धी ह्री बृहुवां श्रुवश्च क्रीञ्चानुप्रयुज्यते लिटि किञ्चानुप्रयुज्यते लिटि विदां कुर्वन् दित्यन्यतरस्यां तावत्पर्यन्तम्। विजया हेतिराजन्। धन्यवाद विजया भगिनी। अस्तु अस्तु जि, नमस्कारः। अहं तु तृतीय अध्याये चतुर्थपादे 1:40 आरभ्य षष्टिपर्यन्तं वक्तुम् इच्छामि। अस्तु, आरम्भं करोमि वा? कृपया आरम्भं करोतु। अस्तु जि। अधिकरणे बन्धः संज्ञायां कर्तृजीवपुरुषयोर्न शिवयोः ऊर्ध्व सुषि परोः उपमाने कर्मणि च कषादिषु यथा विद्यनु प्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समान कर्मकाणां सप्तम्यां हिंसार्थानां च समान कर्मकाणां सप्तम्यां चोपपीड रुदकर्षः समासप्तौ प्रमाणे च अपादाने परिप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपदिपदि स्कन्दां व्याप्यमानो सेव्यमानयोः अस्यति तृशोः क्रियान्तरे कालेषु नाम्न्यादि शीघ्रहोः अव्यये यथा अभिप्रेतयाख्याने कुञ्य इक्तानमूलौ अव्यये यथाभिप्रेताख्याने क्रियत्वानमूलौ अव्यये यथाभिप्रेताख्याने अव्यये यथा अभिप्रेताख्याने कुण्यः कृतानमूलौ कृता नास्ति, क्त्वानमूलौ इक्तान that iktandal is Tamil. त्वानमूलौ त्रियव्यय पवर्गे
तिर्यच्य पवर्गे त्रियच्च पवर्गे जी एकः संशयः अमरकोशे किञ्चित् कालानन्तरम् एव मम तत्र आसन् अस्मि अतः एग्जाम् रिटन् टेस्ट् शैल ऐ रैट् भवती समर्था इति भवती चिन्तयति चेत् अवश्यं लिखतु if you get 70% and above only we will give certificate, otherwise we will not give certificate. I have completed all states exams completely. I have completed including Sanskrit Bharati survey exams maya praptameva uttirnah eva तत्र समर्था कोविद विद्याभूषण एव बैलेन्स् अस्ति शेषः अस्ति सर्वे एग्जामिनेशन् मया कृतम् एव all state wise nearly 37 exams I have passed in Sanskrit for the past 10 to 11 years I am studying all these things. संतोषः मां धन्यवादः. अस्तु जी धन्यवादः. इशु इशु महोदय द्वितीयाध्याये द्वितीयः पादः 41 to 60. सर्वयोर्दारिसहोः सर्वकूलाभ्यकरीषेषु कषः मेघर्तिभयेषु कृञः क्षेमप्रियमद्रेञ्च आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपारसर्वानन्तेषुणः आशिषिहनः अपेक्लेशतमसोः कुमारशीर्षयोर्निमिः लक्षणे दायापत्योष्टकम् अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलफलितनग्नान्धप्रियेषु स्व्यर्थेष्वच्वौ क्रियः करणे क्षुन् कर्तरि भुवः खिष्णुच्छुकयोः स्पृशोनुदके कृन् ऋत्विग्दधृत्सक्तिकुष्णिकञ्चुयुचिकृञ्चाञ्च यदादिषु दृशो नालोचते कञ्च. अस्तु अद्य अत्र समापयामः. येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. अग्रिमसप्ताहे पुनः मिलामः. सोमवासरे सेम् लिङ्क् मध्ये मिलामः. धन्यवादः.